ओम श्रौत्रार्हन्ति चणैर्मुण्यैर्महर्षिभिरार्तिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 34 पाठः गतपाठः प्रवृत्तः। अस्मिन् 34 पाठे सर्वादौ तावत् अस्माभिः उपसर्गाणां विषये कश्चन विशेषः दृष्टः। तत्र उपसर्गस्य योजनेन अथवा प्राक् प्रयोगेण धात्वर्थः परिवर्तितः भवति। तत् हरिकारिकां पुरस्कृत्य नाम एकं पद्यं पुरस्कृत्य अस्माभिः ग्रन्थे पठितम्। उपसर्गेण धात्वर्थः बलात् अन्यत्र नीयते प्रहाराहारसंहारविहारवत् इति। तदर्थं नाम तत्र कानिचन उदाहरणानि अस्मिन्नेव श्लोके द्वितीय-तृतीयपादयोः उक्तानि। प्रहार, आहार, संहार, विहार, परिहार इत्यादि। किञ्च प्रभवति, पराभवति, सम्भवति, अनुभवति, अभिभवति, उद्भवति, परिभवति इत्यादीनि अपि तत्र उक्तानि। तर्हि सर्वत्र अस्माभिः दृष्टं यस्माद् धातोः पूर्वं नाम प्राक् प्रयोगः कृतः वर्तते भिन्नानाम् उपसर्गाणां, सः धातुः तु एकः एव वर्तते। हृञ हरणे हार इति घञन्तं यद् भवति। उपसर्गः भिन्नः वर्तते, किञ्च उपसर्गभेदकारणात् अर्थः अपि भिद्यते, अर्थभेदोऽपि तत्र कश्चन वर्तते इति अस्माभिः दृष्टम्। एवञ्च उपसर्गाः द्योतकाः भवन्ति, क्वचित् विशिष्टस्य अर्थस्य वाचकाः भवन्ति इति तत्र नैव तदेव नाम सत्यं तत्र उक्तं व्याख्यात्र उद्भवति इत्यादौ प्रयुज्यमानः अप्युपसर्गाः द्योतकाः एव न तु वाचकाः इति भावः। एवं खलु द्योत्यत्वं तेषां स्वीक्रियते इति। विशिष्टस्य अर्थस्य प्रतिपादकः वाचकस्तु धातुरेव भवति इति। परन्तु धातुना सह सम्मिल्य विशिष्टस्य अन्यस्य च अर्थस्य प्रकाशनं येन क्रियते सः उपसर्गः भवति इति। तदनन्तरम् अस्माभिः धातुपाठे तत्र धातूनां क्रमे द्वितीयः धातुः एधवृद्धौ इत्याख्यः पठितुम् आरब्धः। तत्र एधवृद्धौ कथन्ताः 36 अनुदात्तेतः नाम इतः अग्रे इतोपि 36 धातवः कत्थधातुं यावत् ते अनुदात्तेतः भवन्ति। अर्थात् अनुदात्तेतत्वस्य फलं तत्र प्रत्ययस्य उत्पत्तिः आत्मनेपदसंज्ञकस्य प्रत्ययस्य उत्पत्तिः भवति। अतः तत्र एधते, एधेते, एधन्ति इत्यादीनि रूपाणि साधितानि। तत्र टेः एत्वार्थं सूत्रम् अस्माभिः पठितं टित आत्मनेपदानां टेरे इति। तस्य अर्थः दृष्टः। टितः लस्य आत्मनेपदानां टेः एत्वं स्यात्, एधते इति रूपं साधितं। तदनन्तरं तत्र
द्विवचने आकारस्य इयादेशः अपेक्षितः, स च आतो ङितः इत्यनेन विधीयते। तदर्थं च ङिदेव अपेक्षितः, तस्यैव आकारस्य इयादेशः क्रियते। एतदर्थम् अङित् यः वर्तते आता, तस्य ङिद्वद्भावकरणाय तत्र सूत्रं पठितम् अस्माभिः। सार्वधातुकमपित् इति तस्य अर्थः दृष्टः। तितोलस्य आत्मनेपदानां क्षन्तव्यः अपित् सार्वधातुकं ङिद्वत् स्यात् इति। तदनन्तरम् आतो ङितः इति सूत्रं पठितम्। अतः परस्य ङितामाकारस्य इय स्यात् इति च तस्य अर्थः दृष्टः। एधेते एधन्ते इति एतद्रूपद्वयं विशेषेण तत्र साधितं, यत्र आकारस्य नाम एधेते इत्यत्र आकारस्य इय इति आदेशः साधितः। एधन्ते इत्यत्र तु नाम आकारः न भवति प्रत्यये, अतः तस्य इयादेशप्रसङ्गोऽपि न भवति। तत्र तु अन्तादेशादिकं प्रवर्तते, तच्च अस्माभिः सर्वं सूक्ष्मतया पठितम्। मध्यमपुरुषे तावत् थासस्ये इति टितः लस्य थासः से स्यात् इति सूत्रं पठितम्। एधसे एधेथे एधद्धे इति मध्यमपुरुषे तत्र रूपाणि साधितानि। सम्यक्। उत्तमपुरुषे तावत् इट् वहि महिङ् इत्येतेषु त्रिषु प्रत्ययेषु परतः, एकवचने तावत् अतोगुणे इत्यनेन गुणे सति नाम एध ए इत्यवस्थायाम् एधे इति रूपं साधितम्। द्विवचने एधः वहे, बहुवचने च एधामहे इति इमानि रूपाणि क्रमशः तत्र साधितानि। ततः नाम एषा लट् प्रक्रिया अस्माभिः साधिता आत्मनेपदपक्षे। नाम आत्मनेपद संज्ञकलादेशानां विधानपक्षे इदं नाम प्रकृते एतावन्ति सूत्राणि पठितानि। इतः कानिचन सूत्राणि आत्मनेपदप्रसङ्गे सर्वत्र अग्रे अनुवर्तिष्यन्ते अपि। सम्यक्। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः। एधावः इति लट उत्तमपुरुषद्विवचने वहि इत्यादेशे टेरे त्वेषपि अतो दीर्घः। एधामः इति लट उत्तमपुरुषद्बहुवचने महि इत्यादेशे टेरे त्वेषपि अतो दीर्घः। महिङिति ङकारस्तङ् प्रत्याहारार्थः नाम महिङ् इत्यत्र ङकारः, तङ् प्रत्याहारः सिद्धः भवतु तदर्थम्। तङ् प्रत्याहारस्य च प्रयोजनं तत्र तङानाम् आत्मनेपदमित्यादिषु अस्माभिः दृष्टमेव, अग्रेपि द्रक्ष्यते। सम्यक्। इति लट् प्रक्रिया नाम एवं रीत्या लट् प्रक्रिया अस्माभिः तत्र पठिता। एतावान् विषयः अस्माभिः भ्वादिगणस्य गतपाठस्य 34 मध्ये पठिताः। अयं 34 पाठः भ्वादिगणस्य प्रवृत्तः। अधुना तावत् 35 पाठः भ्वादिप्रकरणस्यास्य अस्माकं क्रमे तत्र अग्रे भवति आरब्धः। सम्यक्। तत्र पञ्चत्रिंशे पाठे अस्मिन् इदानीं लिट्लकारः अस्माभिः अनुसरणीयः वर्तते। अर्थात् लिट्लकारस्य व्यवस्था तत्र ज्ञेया वर्तते। अत्र महती काचित् व्यवस्था, महांश्च कश्चन सिद्धान्तः अस्माभिः लिट्लकारसम्बद्धः वर्तते, ज्ञातव्यः। अग्रे सूत्रं पठ्यते, तच्च एवम् इजादेश्च गुरुमतो नृच्छः इति। यद्यपि अस्य सूत्रस्य आरम्भात् पूर्वं वयं ज्ञातवन्तः स्मः एव, यत् प्रकृते लिट्लकारस्य आरम्भं वयं कृतवन्तः स्मः। अत्र
एधाञ्चक्रे एधाञ्चक्राते एधाञ्चक्रिरे इत्यादीनि रूपाणि अस्माभिः लिट् लकारे साधनीयानि वर्तन्ते। किञ्च इतः पूर्वं भूधातोः अस्माभिः लिट् लकारस्य रूपाणि दृष्टानि खलु। कथं तानि? तानि तु बभूव बभूवतुः बभूवुः इत्येवं रीत्या साधितानि। परन्तु अधुना तत्र एधाञ्चक्रे एधाञ्चक्राते एधाञ्चक्रिरे इत्येवं रीत्या विशिष्टानि रूपाणि अस्माभिः साधयिष्यन्ते। सम्यक् भवतु। तत्र इदं सूत्रं यत् पठितं तत् सूत्रं पठन्तः क्रमशः अत्र कीदृशी विशिष्टा व्यवस्था वर्तते इत्येतस्मिन् विषये वयं पठन्तः अग्रे गमिष्यामः। तत्र इजादेः इति एकं पदं भवति। इदं पदं पञ्चम्यन्तं पदं भवति। पञ्चमे विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति द्वितीयं। गुरुमतः इति पञ्चम्यन्तं भवति। पञ्चमे विभक्तेः एकवचनान्तम्। अनृच्छः इत्यपि पञ्चम्यन्तं भवति। आहत्य इजादेः च गुरुमतः अनृच्छः एवं चत्वारि पदानि अस्मिन् सूत्रे भवन्ति। एवं खलु। तत्र समासः नाम समासः येषु पदेषु वर्तते तेषां विग्रहः कर्तव्यः। प्रकृते इजादेः इत्यत्रापि विग्रहः द्रष्टव्यः। इच् आदौ यस्य सः इजादिः। तस्मात् इजादेः पञ्चम्यन्तं पदम् इत्युक्तमेव च इति अव्ययपदं गुरुमतः। सम्यक् अत्र विग्रहः द्रष्टव्यः। गुरुः अस्य वर्तते अथवा गुरुः अस्मिन् वर्तते। सः गुरुमान् अथवा गुरु अस्मिन् वर्तते सः गुरुमान् इत्यपि वक्तुं शक्नुमः। गुरु इति व्याकरणशास्त्रे किं भवति इति वयं संयोगे गुरु इत्यत्र पठितवन्तः स्मः। दीर्घञ्च इत्यनेन सूत्रेण च पठितवन्तः स्मः संज्ञाप्रकरणे। एवं खलु। संयोगे गुरुदीर्घञ्च। सम्यक्। संयोगे परतः ह्रस्वोऽपि गुरुसंज्ञकः भवति, दीर्घसंज्ञकः अपि गुरुसंज्ञकः भवति इति तत्र अस्माभिः पठितम्। अतः गुरुः नाम कः इति वयं जानीमः। अतः गुरु अस्मिन् अस्ति इति वा अथवा गुरुः यस्य वर्तते सः गुरुमान् इति भवति। तस्य गुरुमतः। इजादेः इत्यस्य एव विशेषणम् इदं भवति गुरुमतः इति। अतः इदमपि पञ्चम्यन्तमेव भवति। सम्यक्। अनृच्छः इत्यपि समस्तपदम् एकं वर्तते सूत्रे। तत्र व्याख्याता अस्य समस्तपदस्य विग्रहं प्रदर्शयति, कथयति। नयः ऋच्छः इत्यनेन समासे अनृच्छ इत्यस्मात् पञ्चमी इति कथयति। अर्थात् न ऋच्छ अनृच्छ इति। तस्मात् अनृच्छः इति नाम अनृच्छ इति छकारान्तस्य शब्दस्य पञ्चमी विभक्तेः एकवचनान्तम् इदं रूपम् अस्ति। परन्तु नया अत्र ऋच् इत्यस्य समासः वर्तते। ऋच् इति कश्चन धातुः वर्तते। तस्य निषेधः उक्तः वर्तते। यतोहि सोऽपि धातुः इजादिः गुरुमांश्च वर्तते। एवं खलु। तस्य धातोः आदौ कः वर्तते? ऋ इति वर्णः वर्तते। सः कीदृशः वर्तते? इजादिः वर्तते। यतोहि ऋ इति वर्णोऽपि इच् प्रत्याहारे अन्तर्भवति। एवं किल। किञ्च नाम तस्मात् परतः संयोगः वर्तते इति कृत्वा सः गुरुमान् अपि वर्तते। एवं किल। अस्तु। ततः तत्र किं किम् अत्र अनुवर्तते इति कथयति व्याख्याता। धातोः कथयति धातोरेकाचः नाम धातोरेकाचो हलादेः क्रियासंविहारे यङ् इत्यतः धातोः इत्यनुवर्तते। नाम धातोः इत्यस्य अनुवर्तनं भवति। ञङ् प्रत्ययविधायकम् इदं सूत्रं च यङन्तप्रकरणे अस्माभिः अग्रे पठिष्यते। कथयति कास् प्रत्ययात् अर्थात् कास् प्रत्ययादामन्त्रे लिटि
इति सूत्रं वर्तते। इत्यतः आम् इति लिटि इति च अनुवर्तते। आम् इत्यस्यापि अनुप्रयोगो भवति, लिटि इत्यस्यापि अनुप्रयोगः अत्र भवति। सम्यक् कथयति। तदाह इजादिरित्यादिना, नाम सूत्रार्थः अत्र अस्माभिः ध्यानेन द्रष्टव्यः। अधुना किमुक्तम्? इजादिः, इजादिर्यो धातुः गुरुमान्, एवं खलु। नाम यः धातुः इजादिः वर्तते, किञ्च गुरुमान् अपि वर्तते। गुरुः अस्य अस्ति अथवा अस्मिन् अस्ति इति गुरुमान्। अनृच्छः इत्युक्तं खलु मूले, तदेव कथ्यते। ऋच्छत्यन्तः, अनृच्छत्यन्तः, क्षन्तव्यः, अनृच्छत्यन्यः, अन्त्यः, अनृच्छत्यन्यः नाम नैव ऋच्छत्यन्यः। पुनः विभज्य वदामि सूत्रार्थपदानि। इजादिः यः धातुः गुरुमान् ऋच्छत्यन्यः, अर्थात् ऋच्छतेः अन्यः, अर्थात् अथवा ऋच्छतेः भिन्नः, ऋच्छतेः इतरः वा, नाम ऋच्छ न स्यात् इति। यतोहि ऋच्छ इति धातोः अपि इजादिः वर्तते, गुरुमांश्च वर्तते। संयोगे परे इत्यनेन ऋवर्णस्य गुरुत्वं वर्तते, परन्तु सः नापेक्षितः अत्र, तद्भिन्न एव अपेक्षितः। ऋच्छत्यन्यः, यः कोऽपि अन्यः धातुः, ऋच्छति ऋच्छ इत्यस्मात् भिन्नः यः धातुः, ष्टिपानिर्देशः सूत्रार्थे कृतः वर्तते। ऋच्छति अर्थात् ऋच्छ धातुः। सम्यक्। ततः आम् स्यात् लिटि, नाम तादृशात् धातोः परतः आम् इति भवति। तादृशः यः धातुः, तस्मात् परतः आम् इति प्रत्ययः एव अयमपि। आम् इति प्रत्ययः भवति कदा? लिटि, नाम लिट् यदा परतः भवति तदा। सम्यक्। तर्हि पश्यन्तु मित्राणि, वयं प्रकृते एध् इति धातुं स्वीकृतवन्तः स्मः, अथवा धातुपाठे अस्माकं क्रमे द्वितीयः धातुः एषः एध् इति धातुः वर्तते। अयञ्च धातुः इजादिः वर्तते, वयं जानीमः। सम्यक्। यतोहि एकारः इच् प्रत्याहारे अन्तर्भवति। गुरुमान् चापि वर्तते, नाम एकारः दीर्घः भवति, दीर्घवर्णेषु तस्य परिगणनं भवति, अतः अयम् एकारः गुरुमान् अपि वर्तते, गुरुसंज्ञकोऽपि वर्तते। सम्यक्। ततः तत्र उच्यते, आम्, अग्रे किमपि उच्यमानं वर्तते। मूले किमुच्यते पश्यन्तु। सूत्रार्थस्तु अवगतः। तर्हि अत्र एध् लिट्, सम्यक्। लिट् परतः एध् इत्यस्मात् आम् इति भवति। एध् आम्, एधां लिट् इति स्थितिः जायते। सम्यक्। ततः पूर्वमत्र सैद्धान्तिकाः केचन विषयाः सन्ति ज्ञेयाः, श्रोतव्याश्च, ये च सन्ति उच्यमानाः अग्रे। मूले कथयति, आमोमकारस्य नेत्वं, नाम कश्चन वदेत्, भोः अत्र आम् यः विहितः सः आगमः अस्ति। कुतः? यतोहि अयम् उपदेशः अस्ति, किञ्च उपदेशत्वात्, उपदेशे अन्त्यं हलित् स्यात्। अत्र आम् इत्यत्र यः मकारः वर्तते तस्य इत् संज्ञा भवति। सम्यक्। इत् संज्ञा यदि वर्तते तर्हि अयम् आगमः भवति, नाम अस्य आगमत्वं सिद्ध्यति। कुतः? मिदचोन्त्यात् परः इति परिभाषा बलात्, इति विधानबलात्, इति नियमबलात्। किमुच्यते? नाम अचां मध्ये यः अन्त्यः, तस्मात् परतः तस्य एव अवयवत्वेन आगत्य तिष्ठति मित् इति। तर्हि प्रकृते यदि एवं स्यात्, यदि इति संज्ञा अस्य स्यात्, तर्हि तत्र
इजादिः यः वर्तते एधधातुः तस्मात् परतः आगत्य न तिष्ठेत्, परन्तु तस्मिन् यः वर्तते अन्त्यः अच् ए इति सः व्यपदेशिवद्भावेन आदिरपि अन्त्योपि मध्यमोऽपि अन्त्योऽपि अस्तु। तस्मात् परतः आगत्य आ इति तिष्ठेत्। तथा चेत् ए आध् लिट् ए आ अनयोः वृद्धिः स्यात्, वृद्धिः न स्यात्। ए इत्यस्य स्थाने अयादेशः स्यात्। अय आ अया ध लिट् अयाध् लि अयाध् लिट् अनिष्टं रूपं स्यात्। एधां चक्रे तत्र एधां आम् आं नाम मध्ये आं रूपेण यत् श्रूयमाणं वर्तते तन्न श्रूयेत, तच्च अस्य आमः कारणादेव श्रूयते। एवं खलु। अतः अत्र नाम अयम् आं यः विधीयमानः वर्तते तत्र एषः मकारः यः वर्तते सः इत् संज्ञकः नास्ति भोः इति एषा सूचना प्रदीयते आदौ तत्र मूले सामान्येन। किम् आमो मकारस्य नेत्वं नाम आं यः अत्र विहितः इजादेश्च गुरुमतो नृच्छः तस्य यः मकारः वर्तते तस्य इत्वन्न। एवं खलु। तर्हि तत्र शङ्क्यते भोः तस्य मकारस्य इत्वन्न भवति इति वक्तुं भवान् कः? भवान् नाम ग्रन्थकारः अथवा अस्याः पङ्क्तेः लेखकः। किमपि तत्र नियमः इत्यादिकं सूचनीयं खलु। नियमः कश्चन अस्ति, यदि तं सूचयतु। कमपि ज्ञापकं सूचयतु। क्वचित् निषेधवचनं नाम अस्य इत्थं न भवति एतादृशं वार्तिकं वा अस्ति तद्वा सूचयतु। अथवा कश्चन सिद्धान्तः मुनित्रयसम्मतः अस्ति तद्वा सूचयतु। तदा वा वयम् अङ्गीकुर्याम यत् आम् इत्यस्य अत्र इत्थं न भवति, आम् अयं श्रूयते एव इति चेत् तदपि उच्यते। कथयति आस्कासोरिति मूले पश्यन्तु। आस्कासोरां विधानात् ज्ञापकात् इति। अत्र अस्ति समाधानं पूर्वपक्षिणः तत्र विषयस्य नाम प्रकृते किमर्थम् आम् इत्यस्य इत्वं न भवति। सम्यक्। तत्कथं नाम आस्कासोरां विधानात् ज्ञापकात् नाम आस्कासोः आश्च काश्च आस्कासौ तयोः आस्कासोः आं विधानात् आमः विधानम् आं विधानं तस्मात् आं विधानात् ज्ञापकात् नाम आं विधानरूपं यज्ञापकं वर्तते तद्बलात् इति भावः। तर्हि अस्य अर्थः अस्माभिः अत्रैव सम्यक्तया स्पष्टीकर्तव्यः अस्ति। तत्र उच्यते कास् प्रत्ययादाममन्त्रे लिटि इति किञ्चन सूत्रं। सम्यक्। तस्मादेव आम् इत्यस्य अनुवर्तनं जातं खलु। क्व इजादेश्च गुरुमतो नृच्छः इत्यत्र कथयति इति दयायासश्च इति कास् धातोः आस् धातोः च लिटि आम् विहितः। सम्यक्। एवं खलु। कः धातुः मूलतः अत्र परिगण्यते कास् प्रत्ययादाममन्त्रे लिटि इत्यत्र कास् धातुः, दयायासश्च इत्यत्र च आस् धातुः अपि परिगणितः। अतः कास् धातोः आस् धातोः च आम् प्रत्ययः विहितः। सम्यक्। कासाञ्चक्रे इत्यादीनि रूपाणि तत्र साधयिष्यन्ते, अग्रे साधयिष्यन्ते, यथा क्रमं साधयिष्यन्ते। यदा तेषां क्रमः उपस्थितः भविष्यति अस्माकं पुरतः तदा एव तानि रूपाणि साधयिष्यन्ते। समीचीनं। तर्हि तत्र अग्रे कथयति पश्यन्तु। नाम एतावता इदं तु स्पष्टं खलु। कास् धातुः यः वर्तते, आस् धातुः च यः वर्तते तस्य आम् विहितः वर्तते, तस्माद् वा आम् विहितः वर्तते। अग्रे पश्यन्तु। ज्ञेयः मुख्यः विषयः अयमेव।
तत्र मकारस्य इतसंज्ञकत्वे नाम मकारः आम् इति यः वर्तते, इति इत्यत्र मकारस्य इतसंज्ञा यदि स्यात् इतसंज्ञकत्वे कथयति मिदचोन्त्यात् परः इति आकारात् आकारान्तरं स्यात्, अर्थात् उभयत्रापि कास् इति धातौ आस् इति धातौ च यः आकारः वर्तते तस्मात् आकारात् परतः आगत्य आकारः तिष्ठेत्, एवं खलु। सः नाम आकारः नाम आकारान्तरं यद् वर्तते तत् किं तद् आमः आकारः, यतोहि मकारस्य तु इतिसंज्ञा भविष्यति, अथवा इतिसंज्ञा पक्षे एवं भविष्यति, एवं किल। कथयति आकारान्तरं स्यात्, तर्हि का स्थितिः स्यात्, का आ स् आ स् कथयति। ततश्च सवर्णदीर्घे कृते, एवं खलु, नाम द्वयोः अपि आकारयोः सवर्णदीर्घः भवति। कास् आस् कथयति, कास् आस् इत्येव भवति, पुनरपि कास् आस् इत्येव खलु लप्स्यते, तर्हि अपेक्षा का अस्ति आम् विधानस्य, तदेव कथयति इत्येव भवति इति आम् विधिरनर्थकः स्यात्। अतः आम् विधानस्य तु प्रयोजनमेव न स्यात् यदि तत्र आहत्य कास् इत्यत्र का नाम ककारात् परतः आ इत्येव अपेक्षितः अथवा आस् इत्यत्र आ इत्येव अपेक्षितः, तर्हि आम् विधानं किमर्थं, वृथा कार्यं किमर्थं कर्तव्यम्, एवं खलु कथयति। ततश्च सवर्णदीर्घे कृते कास् आस् इत्येव भवति इति आम् विधिरनर्थकः स्यात्, कथयति। अतः आमः मकारस्य न इतसंज्ञा इति विज्ञायते इत्यर्थः। अतः आचार्यस्य आस्कासोः आम् विधानम् एव अत्र ज्ञापकं भवति, यत् प्रकृते नाम आम् इत्यस्य मकारस्य इतसंज्ञा न भवति। यदि इतसंज्ञा न भवति तर्हि मिदचोन्त्यात् परः इति परिभाषा अपि अत्र नोपतिष्ठते। मिदचोन्त्यात् परः इति परिभाषा यदि नोपतिष्ठते तर्हि आम् इत्यस्य आगमत्वं न भवति, परन्तु अस्य विधेयत्वं नाम आदेशत्वेन विधेयत्वं भवति, नाम क्षन्तव्यं प्रत्ययत्वेन विधेयत्वं भवति। नाम एध इति धातोः परतः अथवा इजादिः यः धातुः यत्र यत्र कश्चन वर्तते तस्मात् परतः आगत्य अयम् आम् तिष्ठति इति भावः। सम्यक् तदेव कथयति। तथा च एध आम् ल इति स्थिते नाम इत्यवस्थायां तर्हि आम् विधानं कृतं खलु। एध् आम् ल वस्तुतः अत्र व्यञ्जनरूपः एव मन्तव्यः, यतोहि अकारः उच्चारणार्थकः स्वीकृतः स्यात् व्याख्यात्र इति चिन्तयामि। तत्र व्यञ्जनत्वेन एव एतं स्वीकुर्वन्तु, यतः लिटि इटावितौ भवतः सम्यक् तस्य ल इत्येव अवशिष्यते। कथयति ल इति स्थिते नाम एध आम् ल इति स्थिते, एषा लिटः प्रक्रिया आरब्धा वर्तते। एतावता वयम् एध आम् ल इत्यत्र स्मः, अर्थात् एधां ल इत्यवस्थायां वयं स्मः। सम्यक् इदानीम् अग्रिमाणि कार्याणि अत्र द्रष्टव्यानि वर्तन्ते। तत्र सूत्रम् अग्रिमं पठ्यते। सूत्रं च वर्तते एवम् आमः इति, एवं खलु। तत्र आमः इत्यस्मिन् सूत्रे एकमेव पदं भवति। आम् इति मूलतः अत्र शब्दः भवति, स च शब्दः नाम तस्य च पञ्चमी विभक्तेः एकवचने आमः इति रूपं भवति। समीचीनम्। अर्थः अस्य ज्ञेयः, तदर्थं प्रकृते किं किम् अनुवर्तते इत्यपि अस्माभिः अवधानं तत्र कर्तव्यम्। अग्रे कथयति मन्त्रे घसह्वर, तत्र एकं सूत्रं वर्तते। मन्त्रे घसह्वर्णशब्दहाद् वृचिकृगमिति निभ्यो लयेः
स्वरवैदिकप्रकरणादिषु अग्रे क्वचित् तस्य पठनं भविष्यति। अस्तु, कथयति इत्यतः लेः इति, सम्यक्, लेः इत्यस्य अनुवर्तनं भवति इति भावः। अग्रे कथयति णिक्षत्रियार्षणितः, अर्थात् णिक्षत्रियार्षणितो योनिर्गुणियोः इत्यतः लु इति चानुवर्तते। सम्यक्, यतो हि वयं पश्यन्तः स्मः द्वितीयाध्यायस्य चतुर्थपादस्य इदं सूत्रं भवति। कथयति तदाह आमः परस्य लेरिति। नाम सूत्रार्थं पश्यामः। आमः परस्य लेर्लुक् स्यात्। नाम आम् यः वर्तते तस्मात् परतः यः लि वर्तते, लि अर्थात् तत्र इकारसहितत्वेन निर्देशः एतदर्थं कृतः, लिटः ग्रहणं यथा स्यात् तदर्थं। सम्यक्, अस्तु, किं कथयति आमः परस्य लेः लुक् स्यात्, नाम लिटः यः लि अवशिष्टः वर्तते अथवा लिट् यः वर्तते तस्य लिटः लुक् भवति इति भावः। लुक् अर्थात् प्रत्ययस्य अदर्शनं लुक् भवति इति। सम्यक्, अग्रे कथयति अत्रेदम् अवधेयं, नाम अत्र इदम् अवधानं कर्तव्यं। केचन विचाराः अत्र अन्ये उच्यमानाः सन्ति। वयं लेः लुकं कृतवन्तः स्मः, एधाम् इति अस्माकं पुरतः स्थितिः लब्धा वर्तते सद्यः, ततः अग्रिमं विधानमपि पठनीयं वर्तते। किञ्चित् मूले अनुक्तम् अपि अत्र उपयोगिविषयं कथयन् अस्ति व्याख्याता। पश्यामः, कथयति कृन्मेजन्तः इत्यत्र भवन्तः स्मरेयुः, अस्माभिः कृन्मेजन्तः इति सूत्रम् अव्ययप्रकरणे तत्र पठितम्, एवं खलु? तत्रैव कथयन् अस्ति इत्यत्र कृद्यो मान्तः, नाम कृतसंज्ञकः यः प्रत्ययः मकारान्तः, तदन्तम् अव्ययं, नाम तदन्तं यच्छब्दस्वरूपं भवति तद् अव्ययम् इत्युच्यते, एवं खलु? कथयति इति व्याख्याने एधाम् इति नाव्ययं, नाम एवं रीत्या यदि व्याख्यानं कुर्मः तर्हि एधाम् इति अव्ययं न भवति। सम्यक्, कथयति लिटः एव कृत्वात्, एवं खलु? नाम लिट् यः वर्तते सः एव कृतसंज्ञकः वर्तते, वा न वा? तत्र इजादेश्च गुरुमतोनृच्छः इति यत् सूत्रं वर्तते तत्सूत्रं क्व अस्ति? तत्तु तृतीयाध्यायस्य प्रथमपादस्य 36 सूत्रं वर्तते। कृदधिकारः कुतः आरभ्यते? तत्र नवतितमात् सूत्रादपि अनन्तरं कृदतिङ् इत्युच्यते, एवं खलु? धातोः अधिकारे तिङ्भिन्नाः कृतसंज्ञकाः भवन्ति इत्युच्यते। सम्यक्, तत्तु अग्रे अस्ति, एवं खलु? अतः आम् इति कृतकोटौ नान्तर्भवति, परन्तु लिट् इति तु कृतकोटौ अन्तर्भवति, नाम कृतसंज्ञकः सः वर्तते। अतः नाम एवं रीत्या कृन्मेजन्तः इत्यस्य यदि व्याख्यानं कुर्मः, कथं कृद्योमान्तः, नाम कृतसंज्ञकः यः मकारान्तः वर्तते तदन्तम् अव्ययं भवति इति व्याख्यानं यदा कुर्मः तर्हि एधाम् इत्यस्य अव्ययत्वं न भवति। कुतः? लिटः एव कृत्वात् तस्य च मान्तत्वाभावात्, नाम लिट् एव तत्र कृतसंज्ञकः भवति, न तु आम् इति। यस्तु लिट् वर्तते सः मकारान्तः नास्ति। कथयति तथा च प्रत्ययलक्षणेन कृदन्तत्वात् प्रातिपदिकत्वे, एवं खलु? नाम अत्र प्रत्ययलक्षणं समाश्रित्य कृदन्तत्वं लभ्यते। नाम प्रत्ययलक्षणं नाम लिट् इति प्रत्ययः, तस्य लुक् कृतः खलु केन? आमः इत्यनेन। पुनः तं वयं प्रत्ययलक्षणत्वेन आश्रयेम, नाम प्रत्ययलक्षणत्वेन सः तत्र अस्ति। कथयति कृदन्तत्वात् प्रातिपदिकत्वे, नाम कृदन्तत्वात् तत्र प्रातिपदिकत्वम् अपि सम्पद्यते। कस्य? एधाम् इत्यस्य। कथयति स्वाद्युत्पत्तौ, नाम स्वादेः उत्पत्तिः, नाम स्वादिनां प्रत्ययानां तत्र उत्पत्तिः भवति। कथयति आमः इति लुक्, एवं खलु?
आमः इत्यनेन नाम आमः इत्यनेन सूत्रेण लिटः लुक् भवति। एवं किल? नाम आमः इत्यनेन सूत्रेण ततः परतः यः वर्तते सु प्रत्ययः, नाम सुवा स्वाद्युत्पत्तौ इत्युक्तं खलु। तस्य सु इत्यस्य आमः इत्यनेन सूत्रेण लुक् भविष्यति। कुतः? नाम लेः इति तु नानुवर्तते, नाम लेः तत्र अनुवर्तनं न भवति इति केषाञ्चन मते। एवं खलु। परन्तु यदा एवं रीत्या सूत्रार्थः क्रियते कस्य, कृण्मेजन्तः इत्यस्य, तत्र उक्तं खलु कृद्यः मान्तः तदन्तम् अव्ययम् इति व्याख्याने एधाम् इत्यस्य अव्ययं न, नाम अव्ययं नास्ति। कुतः? लिटः एव कृत्वात्, नाम लिटेव तत्र कृतसंज्ञकः वर्तते, तस्य च मान्तत्वं नास्ति, मान्तत्वाभावः वर्तते। कथयति? तथा च प्रत्ययलक्षणेन कृदन्तत्वात् प्रातिपदिकत्वे, कृदन्त प्रत्ययलक्षणत्वेन लिट् तत्र आश्रीयते, अतः एधाम् इत्यस्य प्रातिपदिकत्वं भवति, ततः सूत्पत्तिः भवति, ततः आमः इत्यनेन सुपः लुक् भवति। वा न वा? अर्थात् आहत्य अस्मिन् पक्षे अपि, नाम यस्मिन् पक्षे अव्ययत्वं नास्ति, नाङ्गीक्रियते कैश्चित्, इत्थं सूत्रार्थम् उक्त्वा, कथं कृद्यो मान्तः तदन्तम् अव्ययम्, अत्र तु कृतियः वर्तते, सः तु लिट् अस्ति, सः मकारान्तः नास्ति खलु। एवं खलु। परन्तु पदत्वं तु एवं रीत्या अपि तस्य सम्भवत्येव, कस्य? आमन्तस्य। सम्यक्। अग्रे कथयति, मान्तं कृदन्तम् अव्ययम् इति व्याख्याने तु एवं रीत्या सूत्रार्थकरणे कस्य? कृण्मेजन्तः इत्यस्य भेदः अस्ति। पूर्वं पश्यन्तु किमुक्तं, कृद्यः मान्तः तदन्तम् अव्ययं, परन्तु अधुना किमुच्यमानं वर्तते, मान्तं कृदन्तम् अव्ययम् इति, नाम मकारान्तं यद् कृदन्तं वर्तते तस्य तद् अव्ययं भवति इति कथयति। इति व्याख्याने तु प्रत्ययलक्षणेन कृदन्तत्वात्, एवं खलु, लिट् प्रत्ययलक्षणत्वेन आश्रीयते, तर्हि अस्य मकारान्तस्य कृदन्तत्वमपि सम्भवति, एधामिति मान्तम् अव्ययं भवति। तथा चेत् एधाम् इत्यस्य तत्र मान्तत्वेन अव्ययत्वं भवति। सम्यक्। कथयति, ततः सुबुत्पत्तौ, नाम ततः सुबुत्पत्तिः अत्र भवति, ततः उच्यते सुबुत्पत्तौ अव्ययादाप्सुपः इति लुक्, नाम अव्ययत्वमस्य अस्ति चेत् अव्ययादाप्सुपः इत्यनेन तस्य लुक् भवति। सम्यक्। एधाम् इति अवशिष्यते। कथयति, आमः इत्यनेन तु परिशेषा लेरेव लुकुसिद्धेः, नाम तर्हि ततः परम् आमः इत्यस्य सूत्रस्य प्रवृत्त्या एवं रीत्या अर्थकरणपक्षे परिशेषात्, नाम तर्हि ततः परतः लिडेव खलु अवशिष्यते। कथयति, लेः एव लुकुसिद्धेः, लेरिति नानुवर्तनीयं, नाम लेः इत्यस्य अनुवर्तनस्य तत्र अपेक्षा एव नास्ति। कथयति, आमः परस्य लेरिति, तर्हि मूले यदुक्तं खलु आमः परस्य लेर् लुक् स्यात्, कथयति, इति विवरणवाक्ये तु लेरिति स्पष्टतार्थमेव, न स्पष्टार्थमेव, न स्पष्टतया तत्र स्पष्टप्रतिवृत्त्यर्थं तत्र लेः इत्युक्तं, तद् न उच्यते चेदपि परतः लिटः ल एव अथवा अर्थात् लि एव अवशिष्यते, लि अर्थात् ल इत्येव अर्थः। लेरेव तत्र लुक् भवति, अतः स्पष्टतार्थं तत्र उक्तं, ततः लेः इत्यस्य अनुवर्तनं कर्तव्यमिति नास्ति। कथयति, एवञ्च एधाम् इति अव्ययं न वा इति पक्षद्वयं, अव्ययम् अस्ति इति एकः पक्षः, यः च अत्रैव श्रुतः अस्माभिः, नास्ति इत्यपि एकः पक्षः। कथयति, उभयथापि सुबन्तं पदमिति भाष्ये स्पष्टम्। एवं खलु, नाम तदिदम् उभयथापि सुबन्तं पदं भवत्येव इति भाष्ये स्पष्टतया उच्यते। एधाम् इति सुबन्तत्वं भजते इति भावः। किमर्थं सुबन्तत्वं? तस्य प्रयोजनम् अग्रे आगमिष्यति।
वयम् एधाञ्चक्रे इति अनुस्वारयुक्तमपि एकं रूपं साधयिष्यामः। एधाञ्चक्रे इति अनुनासिकयुक्तमपि एकं रूपं एवं नैव तत्र परसवर्णयुक्तमपि एकं रूपं साधयिष्यामः। एधाञ्चक्रे नाम तद् मकारस्य अनुस्वारः अनुस्वारस्य च चवर्गपञ्चमः ञकारः परसवर्णत्वेन तत्र आगमिष्यति। एकं तादृशमपि रूपं भवितुम् अर्हति। एकं रूपं तत्र अनुस्वारयुक्तमपि भवितुम् अर्हति। सम्यक्। अतः सुबन्तं पदं नाम उभयथापि अव्ययत्वं स्वीकुर्मः अव्ययत्वं न स्वीकुर्मः इत्येवम् उभयथापि प्रकृते तत्र पदत्वम् एधाम् इत्येतस्य सुबन्तत्वम् एधाम् इत्येतस्य भवति। सम्यक्। परन्तु अव्ययत्वं यस्मिन् पक्षे न स्वीकृतं किल तस्मिन् पक्षे स्वाद्युत्पत्तौ आमः इति लुक् उक्तं खलु। नाम आमः इत्यनेन स्वादिप्रत्ययस्य लोपः भवति नाम सु इत्यस्य लुक् भवति। तर्हि ततः परतः यः लि वर्तते तस्य लुक् केन तस्य लुक् तु अपेक्षितमेव किल। अतः तच्चिन्तनीयमस्ति। अव्ययत्वपक्षे तु क्लेशः नास्ति। अव्ययत्वपक्षे तु सु इत्यस्य लुक् भवति। तदनन्तरम् आमः इत्यनेन लेः इत्यस्यापि लुक् भवति। लेः इत्यस्य लुक् अपेक्षितः अग्रिमा प्रक्रिया यदि निर्वाह्या तर्हि पश्यामः कदाचित् अस्य नाम अत्र प्रथमपक्षे लेः लुक् कर्तव्यो वा न वा इति एतस्मिन् पक्षे नाम यस्मिन् पक्षे अव्ययत्वं नोक्तं यतोहि अव्ययत्वं यस्मिन् पक्षे नास्ति तस्मिन् पक्षे तु व्याख्यात्रा किम् उक्तमस्ति तदेव खलु उक्तम् अस्ति। नाम आमः इत्यनेन सु इत्यस्य लुक् भवतु आमः इत्यनेन लेः लुक् भवतु इति तु नोक्तवान् सः। किञ्च आमः इत्यनेन एककालावच्छेदेन एकस्य सु इत्यस्यैव लुक् कर्तुं शक्यः वा न वा। पुनः सः लेः अपि लुकं कुर्यात् इति यदि व्याख्यानमत्र स्यात् तर्हि तादृशं व्याख्यानं सद्यः न दृश्यते। अत्र कश्चन विशेषः स्यात् यदि अग्रे स्पष्टीभविष्यति। सम्यक्। अस्तु। एवं तर्हि एतावता अस्माकं सविधे तत्र एधाम् इति स्थितिः लब्धा वर्तते। लिटः तु लुक् जातः वर्तते आमः इत्यनेन। सम्यक्। अधुना प्रकृते अत्र अनुप्रयोगस्य विषये उच्यते। कथमस्ति प्रथमपुरुषस्य एकवचने रूपम् एधाञ्चक्रे। तच्चक्रे इति कथं लप्स्यते चक्रे इति रूपम् इति चेत् एधाम् एतदनन्तरं कृ धातुः यदा युक्तः भविष्यति तस्मात् प्रकृते लिट्लकारस्य प्रक्रिया या भवति तस्याः प्रवृत्तिः यदा भविष्यति तदा चक्रे इति लप्स्यते। परन्तु तस्याः प्रक्रियायाः करणाय अत्र किञ्चित् अस्माभिः विधानं पठनीयं वर्तते इतोपि। तदर्थम् अग्रे कथयति पश्यन्तु। कृञ्चानुप्रयुज्यते लिटि इत्यस्ति। सम्यक्। तदिदं ज्ञेयं वर्तते। तत्र सूत्रस्य अस्माभिः पदपरिचयः सर्वादौ अत्र ज्ञेयः। सूत्रे प्रथमं पदं भवति कृञ् इति एवं किल। इदञ्च पदं भवति प्रथमान्तं प्रथमा विभक्तेः एकवचनान्तम् इदं पदं भवति। सम्यक्। द्वितीयं पदं भवति च। इदं पदं तु तत्र
अव्ययपदं भवति। सम्यक्। अनुप्रयुज्यते। अनुप्रयुज्यते इति अनु अपि च प्र इति उपसर्गद्वयपूर्वकात् युज् इति यः धातुः वर्तते तस्मात् कर्मणि लटि प्रयोगः एषः भवति। एवं खलु। क्रिञ्च अनुप्रयुज्यते लिटि चतुर्थं तत्र पदं भवति लिटि। क्रिञ्च अनुप्रयुज्यते लिटि। लिटि इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। आहत्य चत्वारि पदानि अस्मिन् सूत्रे वर्तन्ते। एकं क्रियापदं कर्मणि विहितम् अनुप्रयुज्यते इत्यपि अत्र पठितम्। सम्यक्। अधुना तत्र अस्माभिः अत्र किं किम् अनुवर्तते इत्यपि द्रष्टव्यम् अस्ति। अत्र विग्रहः कर्तव्यः इति नास्ति, यतोहि समस्तपदं किमपि नास्ति। व्याख्याता कथयति कास्प्रत्ययादाममन्त्रे लिटि इत्यतः आम् इत्यनुवृत्तं पञ्चम्या विपरिणम्यते। एवं खलु। इतः आमः अनुवृत्तिः अस्माभिः इजादेश्च गुरुमतोऽच्छः इत्यत्रापि गृहीता। सम्यक्। तत्र क्रिञ्चानुप्रयुज्यते लिटि इत्यत्रापि गृह्यते, परन्तु पञ्चम्यन्ततया अत्र लभ्यते आम् इति, नाम आमः एवं रीत्या कथयति। प्रत्ययग्रहणपरिभाषया तदन्तं गृह्यते। एवं खलु। प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति च वयं जानीमः। कथयति लिटिपरे यः क्रिञ, लिटिपरे यः क्रिञ सः अनुप्रयुज्यते इति अन्वयः। नाम एवं रीत्या सम्बन्धः अत्र ज्ञेयः इति। फलितमाह आमन्ताल्लिट्पराः इति, नाम सूत्रार्थः अवलोक्यताम्। आमन्ताल्लिट्पराः, लिट्पराः नाम कोऽर्थः तदपि स्पष्टीकरोति व्याख्याता। लिट् शिरस्काः इत्यर्थः। एवं खलु। आमन्तात् लिट्पराः नाम लिट् शिरस्काः, लिट् शिरसि वर्तते येषां ते लिट् शिरस्काः। शिरसि नाम अस्य अर्थः वर्तते परतः इत्यर्थः। ऊर्ध्वम् इति शब्दः, उपरिष्टात् इति शब्दः, शिरसि इति शब्दः, शिरश्शब्दश्च, एते शब्दाः परे परतः इत्येतस्मिन् अर्थे अपि प्रयुज्यन्ते। कोऽर्थः नाम तद् आमन्तात् लिट्पराः नाम आमन्तः यः वर्तते, यथा अस्माकं सविधे एधाम् इति पदम् आमन्तं लब्धं वर्तते। सम्यक्। तस्मात् लिट्पराः नाम के नाम कृ इत्यादयः धातवः। नाम तादृशः कृ धातुः अथवा तादृशः कृ भू अस् एतेषु विद्यमानाः केचन धातवः, एते धातवः एधाम् इति आमन्तात् परतः तादृशाः अनुप्रयोक्तव्याः येभ्यः अपि परतः लिट् भवति इति भावः। सम्यक्। कथयति कृभ्वस्तय इति मूले पश्यन्तु। आमन्ताल्लिट्परः नाम सम्पूर्णतया सूत्रार्थं पश्यामः। आमन्तात् लिट्पराः कृभ्वस्तयः अनुप्रयुज्यन्ते इति। व्याख्याता कथयति क्रिञ इत्यनेन कृभ्वस्तीनां ग्रहणमिति भावः। नाम सूत्रे क्रिञ इति पठितः खलु। क्रिञ्चानुप्रयुज्यते लिटि। सः क्रिञ् एकः डुक्रिञकरणे इत्येव धातुः नास्ति। सः क्रिञ् तत्र भू इत्यस्य धातोः अपि ग्रहणं कारयति। अस् इति अस्य अस्भुवि इत्यस्यापि धातोः ग्रहणं कारयति।
यस्मात् एधाञ्चक्रे एधां चक्राते एधाञ्चक्रिरे इत्यादीनि कृ धातोः अनुप्रयोगद्वारा रूपाणि तु लभ्यन्ते एव, परन्तु भूधातोः अनुप्रयोगद्वारा एदहं बभूव एदहं बभूवतुः एदहं बभूवः इत्यादीनि अपि रूपाणि तत्र लभ्यन्ते। किञ्च तत्र अस्धातोः अनुप्रयोगे एधमास एधमासतुः एधमासुः इत्यादीन्यपि रूपाणि लप्स्यन्ते। त्रिविधानि रूपाणि अत्र अस्माभिः साधनीयानि वर्तन्ते। क्रियधातोः अनुप्रयोगे 9, भूधातोः अनुप्रयोगे 9, अस्धातोः अनुप्रयोगे च 9। एवं खलु? एवं रीत्या एतावन्ति रूपाणि अत्र अस्माभिः साधनीयानि वर्तन्ते। 27 रूपाणि अत्र आहत्य लिटि साधनीयानि वर्तन्ते, परन्तु तदर्थं सम्यक्तया सिद्धान्तशः एकैकमपि वाक्यम् अस्माभिः अग्रे अत्र अस्ति श्रोतव्यं। सम्यक् कथयति अनुप्रयुज्यन्ते इति, नाम सूत्रार्थे उक्तं खलु अनुप्रयुज्यन्ते इति। तस्य व्याख्यानं करोति, नाम प्रशब्दात् अनुशब्दात् च अव्यवहिताः पश्चात् प्रयुज्यन्ते इत्यर्थः। पश्चात् प्रयुज्यन्ते सम्यक्, नाम तत्र अनु उपसर्गात् अनु अपि च प्र इति उपसर्गद्वयं तत्र प्रयुक्तं खलु। प्रशब्दात् अनुशब्दात् च अव्यवहिताः पश्चात् प्रयुज्यन्ते, नाम आमन्तात् परतः अव्यवहिताः एव स्युः के कृ भू अस्। एतेपि कीदृशाः स्युः, लिट् एतेभ्यः परतः स्यात्। सम्यक्, अतः प्रथमतया यः लिट् उत्पन्नः तस्य तु लोपः कृतः, सः नास्ति। सम्यक्, तन्नास्ति। समीचीनं कथयति। पश्चात् नाम एषः अन्यः लिट् अस्ति यश्च कृ भू अस् इत्येतेषाम् अनुप्रयोगेण अत्र युक्तः भवति इति भावः। समीचीनं कथयति। विपर्यासनिवृत्त्यर्थं व्यवहितनिवृत्त्यर्थं च इति वार्तिकात् भाष्यात् च इति। एवं खलु, नाम प्रकृते तत्र विपर्यासस्य निवृत्तिः भवतु अथवा व्यवहितत्वस्यापि निवृत्तिः भवतु। तत्र विपर्यासनिवृत्त्यर्थं व्यवहितनिवृत्त्यर्थं च इति वार्तिकात् भाष्यात् च, नाम एवं रीत्या वार्तिकमपि अस्ति भाष्यमपि वर्तते। एवं खलु, नाम अत्र अनु प्र इति आभ्यां द्वाभ्याम् उपसर्गाभ्यां यौ च उपसर्गौ युज् धातोः पूर्वम् अत्र प्रयुक्तौ वर्तेते, तद् एतदर्थमेव स्तः। नाम साक्षात् आमन्तं यद् वर्तते तस्मात् परतः आगत्य कृ भू अस् इत्यनयोः पर्यायेण अनुप्रयोगः भवति यदा एते त्रयः अपि धातवः लिट् पराः भवन्ति इति। एवं खलु, तत्र आमः पूर्वम् एतेन स्युः, आम् यस्मात् विहितः तत्र आमः पूर्वम् एतेन स्युः, अथवा तत्र नाम विपर्यासस्य निवृत्तिः। विपर्यासो नाम अन्यस्य अन्यरूपग्रहणम् अथवा विपरीतम् अयनं, विपरीता गतिः, सः विपर्यासः इत्युच्यते। एवं खलु, नाम प्रकृते आमः पूर्वं वा अथवा आमः अनन्तरं वा अथवा लिटः परतः कृधातुः वा अथवा भूधातुः अपि लिटः परतः इति एवं न, अथवा मध्ये कस्यचित् अन्यस्य तत्र व्यवधाने सत्यपि एते कृभ्वस्तयः लिट् पराः प्रयोक्तुं शक्यन्ते, एतादृशः वा अर्थः अत्र उपस्थितः न भवतु।
आमन्तात् अव्यवहिताः एव एते कृभु अस् एते प्रयोक्तव्याः लिट्पराः इत्येतदर्थम् अनु अपि च प्र इति द्वयं तत्र प्रयुक्तम्। इति भाष्ये वार्तिकं भाष्यं चापि अत्र प्रमाणं भवति। तत्रापि विपर्यासनिवृत्त्यर्थं व्यवहितनिवृत्त्यर्थं च इति अयम् अर्थः भाष्ये यः प्रतिपादितः वर्तते सोऽपि अनु अपि च प्र इति आभ्यां द्वाभ्याम् एव अर्थः स्वीकृतः भवति। कथयति एवञ्च तं पातयां प्रथमासा पपात पश्चात् प्रभ्रंशयान् यो नहुषं चकार इत्यादि प्रयोगाः प्रामादिकाः एव इति। पश्यन्तु विपर्यासम् अथवा व्यवहितत्वं कथम् उक्तं वर्तते पश्यन्तु। तं पातयाम् इति तु वर्तते आमन्तं। ततश्च प्रथमम् आस् इति नाम तत्र अस् धातुः यः वर्तते सः पश्चात् प्रयुक्तः वर्तते। प्रथमम् आस पपात पश्चात् इति। तर्हि पातयामास इति एकत्रैव वक्तव्यमासीत्। तत्र पातयाम् आस इत्यनयोः मध्ये प्रथमम् इति मध्ये आगत्य केनचन कस्यचित् भिन्नस्य प्रयोगः कृतः वर्तते। पातयाम् इति पदं पृथक्तया प्रयुक्तवान्, आस इति लिटः प्रयोगः असधातोः इति पृथक्तया प्रयुक्तवान् कश्चन कविः। एवं न कर्तव्यम्, प्रमादः अयम्। अपि च प्रभ्रंशयां यो नहुषं चकार, अत्रापि प्रभ्रंशयाम् इति आमन्तम् एकं पदं वर्तते, मध्ये यो नहुषम् इति आभ्यां व्यवधानं वर्तते। चकार इति पृथक्तया पठितवान्। प्रभ्रंशयान् चकार इति वक्तव्यम् आसीत्, परन्तु तथा अनुक्त्वा प्रभ्रंशयाम् इति पृथक्तया पदं नीतवान्, चकारः इति पृथक् स्थले स्थापितवान्, मध्ये यो नहुषम् इति आभ्यां पदाभ्यां तत्र व्यवधानं कृतवान्। तदिदं न युज्यते। एते प्रयोगाः तु प्रामादिकाः एव सन्ति। यतोहि आचार्येण तत्र नाम सूत्रकारेण अनु अपि च प्र इत्यनयोः उपसर्गयोः पूर्वकतया युजधातुः एतदर्थमेव प्रयुक्तः अनुप्रयुज्यते इत्यत्र यत् प्रकृते कीदृशोऽपि विपर्यायो वा व्यवधानत्वं वा न भविष्यति, न भवेत्। केषु आमन्तं कयोः आमन्तं यद् वर्तते किञ्च लिट्परः यः क्रिय लिट्परः यः भूलिट्परः यः वा अस् वर्तते इत्यनयोः व्यवधानं नापेक्षितं यथा तत्र कैश्चित् कविभिः कृतं दृश्यते। सः प्रमादः सुतरां प्रमादः एव इत्येव साक्षात् उक्तं वर्तते। अतः तत्र अस्माभिः जागरूकैः भाव्यं, यतोहि आमन्तात् साक्षात् अव्यवहितत्वेन एव अस्माभिः कृभुहादीनां तत्र अनुप्रयोगः कर्तव्यः। एवं किल। अग्रे कथयति धातोः आं स्यात् कृञ्चानुप्रयुज्यते इति उक्तसमुच्चयार्थः चकारः इति। नाम तत्र चकारः अपि पठितः खलु, क्व कृञ्चानुप्रयुज्यते नाम कृञ्च इति सः कुतः नाम धातोः आं स्यात् कृञ्चानुप्रयुज्यते नाम आदौ धातोः कस्माच्चित् धातोः आं भवति, तदनन्तरम् आमन्तात् कृञः अनुप्रयोगः भवति इति भावः। एवं खलु। तत्र धातोः आदौ कस्माच्चित् आं भवेत्, तादृश आमन्तात् क्रिया भवेत् इति एतादृशस्य अनुक्तस्यापि अर्थस्य सङ्कलनाय चकारः प्रकृते पठितो वर्तते इति भावः। सम्यक्। अत्र ज्ञेयम् इतोपि वर्तते।
सद्यः वयं क्रिञ्चानुपृज्यत्रिटि इत्यस्य सामान्येन सूत्रार्थं पठितवन्तः। अग्रे अत्र विशिष्टः सिद्धान्तः अस्माभिः पठनीयः वर्तते। सद्यः तावत् अद्यतनं पाठं वयम् अत्रैव उपसंहरन्तः स्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुहादिप्रकरणस्यास्य 35 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।